ಶ್ರೀಮದ್ ವಾಲ್ಮೀಕಿ ರಾಮಾಯಣ ಸುಂದರಕಾಂಡ ४ सर्गः हनुमत्प्रेषणम्। श्रुत्वा तु वचनं तस्य वायुसूनोर्महात्मनः उवाचात्महितं वाक्यं सीतासुरसुतोपमा। त्वां दृष्ट्वा प्रियवक्तारं सम्प्रहृष्यामि वानरा। अर्धसञ्जातसस्येव वृष्टिं प्राप्य वसुन्धरा। यथा तं पुरुषव्याघ्रं गात्रैः शोकाभिकर्षितैः संस्पृशेयं सकामाहं तथा कुरु दयां मयि। अभिज्ञानञ्च रामस्य दद्याहरिगणोत्तमा। क्षिप्तामिषीकां काकस्य कोपादेकाक्षिशातनीं मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः। त्वया प्रनष्टे तिलके तं किल स्मर्तुमर्हसि। सवीर्यवान् कथं सीतां हृतां समुन्मन्यसे। वसन्तीं रक्षसां मध्ये महेन्द्रवरुणोपमः। एष चूडामणिर्दिव्यो मया सुपरिरक्षितः। एतं दृष्ट्वा प्रहृष्यामि व्यसने त्वामिवानघ। एष निर्यातितः श्रीमान् मया ते वारिसम्भवः। अतः परं न शक्ष्यामि जीवितुं शोकलालसा। असह्यानि च दुःखानि वाचश्च हृदयच्छिदः। राक्षसीनां सुघोराणां त्वत्कृते मर्शयाम्यहं। धारयिष्यामि मासं तु जीवितं शत्रुसूदना। मासादूर्ध्वं न जीविष्ये त्वया हीन नृपात्मजा। घोरो राक्षसराजोऽयं दृष्टिश्च न सुखामयी। त्वां च श्रुत्वा विषज्जन्तं न जीवेयमहं क्षणं। वैदेह्यावचनं श्रुत्वा करुणं साश्रुभाषितम्। अथाब्रवीन्महातेजा हनुमान्मारुतात्मजः। त्वच्छोकविमुखो रामो देवि सत्येन ते शपे। रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते। कथञ्चिद्भवति दृष्ट्वा न कालः परिशोचितुम्। इमं मुहूर्तं दुःखानामन्तं द्रक्ष्यसि भामिनि। तावुभौ पुरुषव्याघ्रौ राजपुत्रावरिन्दमौ। त्वद्दर्शनकृतोत्साहो लङ्कां भस्मीकरिष्यतः। हत्वा तु समरे क्रूरं रावणं सह बान्धवं। राघवौ त्वां विशालाक्षी स्वां पुरीं प्रापयिष्यतः। यत्तु रामो विजानीयादभिज्ञानमनिन्दिते। प्रीतिसञ्जननं तस्या भूयस्त्वं दातुमर्हसि। साब्रवीद्धि त्वमेवेति मयाभिज्ञानमुत्तमम्। एतदेव हि रामस्या दृष्ट्वा मत्केशभूषणं। श्रद्धेयं हनुमान् वाक्यं तव वीर भविष्यति। सतं मणिवरं गृह्य श्रीमान् प्लवगसत्तमः। प्रणम्य शिरसा देवीं गमनायोपचक्रमे। तमुत्पातकृतोत्साहम् एव अवेक्ष्य हरिपुङ्गवं। वर्धमानं महावेगम् उवाच जनकात्मजा। अश्रुपूर्णमुखी दीना बाष्पगद्गदया गिरा। हनुमान् सिंहसङ्काशौ भ्रातरौ रामलक्ष्मणौ। सुग्रीवं च सहामात्यं सर्वान् ब्रूयाह्यनामयम्। यथा स च महाबाहुर्मां तारयति राघवः। अस्मादुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि।
इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभर्सनं च भ्रूयास्तु रामस्य गतः समीपं शिवश्च तेद्वास्तु हरिप्रवीर स राजपुत्र्या प्रतिवेदितार्थः कपिः कृतार्थः परिगृष्टचेताः अल्पावशेषं प्रसमीक्ष्य कार्यं दिशं ह्युदीचिं मनसा जगाम। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनुमत्प्रेषणं नाम 40 सर्गः। अथ 41 सर्गः। प्रमदावनभञ्जनं स च वाग्भिः प्रशस्ताभिर्गमिष्यन् पूजितस्तया तस्माद्देशादपक्रम्य चिन्तयामास वानरः अल्पशेषमिदं कार्यं दृष्टेयामसि ते क्षणा त्रीनुपायानतिक्रम्य चतुर्थ इह दृश्यते न सामरक्षसु गुणाय कल्पते न दानमर्थोपचितेषु युज्यते न भेदसाध्या बलदर्पिता जनाः पराक्रमस्त्वेव ममेह रोचते न चास्य कार्यस्य पराक्रमादृते विनिश्चयः कश्चिदिहोपपद्यते हतप्रवीराश्चरणे हि राक्षसाः कथञ्चिदीयुर्यदि वा आद्यमार्धवं काये कर्मणि निर्दिष्टे यो बह्यून्यपि साधयेत् पूर्वकार्यविरोधेन स कार्यं कर्तुमर्हति न ह्येकः साधको हेतुः स्वल्पस्यापीह कर्मणः ये ह्यर्थं बहुधा वेदा सा समर्थोऽर्थसाधने इहैव तावत्कृतनिश्चयो ह्ययं यदि व्रजेयं प्लवगेश्वरालयं परात्मसम्बर्धविशेषतत्त्ववित्ततः कृतं स्यान्मम भर्तृशासनं कथं नु कल्वद्य भवेत् सुखागतं प्रसह्य युद्धं मम राक्षसैः सह तथैव कल्वात्मबलं च सारवत् सम्मानयेन्मां चरणे दशाननः ततः समासाद्य रणे दशाननं समन्त्रिवर्गं सबलप्रयायिनं हृदि स्थितं तस्य मतं बलं च वै सुखेन मत्वाहमितः पुनर्व्रजे इदमस्यानृशंसस्यानन्दनोपममुत्तमं वनं नेत्रमनः कान्तं नानाद्रुमलतायुतम् इदं विध्वंसयिष्यामि शुष्कं वनविमानलः अस्मिन् भग्ने ततः कोपं करिष्यति दशाननः ततो महत्साश्वमहारथद्वीपं बलं समादेक्ष्यति राक्षसाधिपः त्रिशूलकालाय सपट्टसायुधं ततो महद्युद्धमिदं भविष्यति अहं तु तैः संयति चण्डविक्रमैः समेत्य रक्षोभिरसह्य विक्रमः निहत्य तद्रावणचोदितं बलं सुखं गमिष्यामि कपीश्वरालयम् ततो मारुतवत् क्रुद्धो मारुतिर्भीमविक्रमः ऊरुवेगेन महता द्रुमान् क्षेप्तुमथारभत ततस्तु हनुमान् वीरो बभञ्ज प्रमदावनं मत्तद्विजसमाघुष्टं नानाद्रुमलतायुतं तद्वनं मथितैर्वृक्षैः भिन्नैश्च सलिलाशयैः चूर्णितैः पर्वताग्रैश्च बभूवप्रियदर्शनं नानाशकुन्तविरुतैः प्रभिन्नैः सलिलाशयैः ताम्रैः किसलयैः क्लान्तैः क्लान्तद्रुमलतायुतं न बभो तद्वनं तत्रादावानलहतं यथा व्याकुलावरणारेजोर्विह्वला इव तालताः लतागृहैश्चित्रगृहैश्च नाशितैः महोरगैर्व्यालमृगैश्च निर्दुतैः शिलागृहैरुन्मथितैस्तथा गृहैः प्रनष्टरूपं तदभून्महद्वनं
सा विह्वला शोकलता प्रताना वनस्थली शोकलता प्रताना जातदशस्या प्रमदा वनस्या कपिर्बलाद्धि प्रमदा वनस्या सतस्य कृत्वार्थपतेर्महाकपिः महद्वलीकं मनसो महात्मनः युयुत्सुरेको बहुभिर्महाबलैः श्रिया ज्वलं स्तोरणमास्थितः कपिः। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे प्रमदावनभञ्जनं नाम एकचत्वारिंशः सर्गः। 24 सर्गः किङ्करनिषूदनम्। ततः पक्षिनिनादेन वृक्षभङ्गस्वनेन च बभूवस्त्राससम्भ्रान्ताः सर्वे लङ्कनिवासिनः विद्रुताश्चाभयत्रस्ता विनेदुर्मृगपक्षिणः रक्षसां च निमित्तानि क्रोणानि प्रतिपेदिरे। ततो गतायां निद्रायां राक्षस्यो विकृताननाः तद्वनं ददृशुर्भग्नं तं च वीरं महाकपिं सता दृष्ट्वा महाबाहुर्महासत्त्वो महाबलः चकारासु महद्रूपं राक्षसीनां भयावहं ततस्तं गिरिसङ्काशं मतिकायं महाबलं राक्षस्यो वानरं दृष्ट्वा पप्रच्छुर्जनकात्मजां कोऽयं कस्य कुतो वायं किन्निमित्तमिहागतः कथं त्वया सहानेन संवादः कृत इत्युत आचक्ष्वनो विशालाक्षि मा भूते सुभगो भयं संवादमसितापाङ्गे त्वया किं कृतवानयम् अथाब्रवीत्तदा साध्वी सीता सर्वाङ्गसुन्दरी रक्षसां कामरूपाणां विज्ञाने मम का गतिः योऽयमेवाभिजानीता योऽयं यद्वा करिष्यति अहिरेवाह्येः पादाञ्विजानाति न संशयः अहमप्यस्य भीतास्मि नैव जानामि कोऽन्वयम् वेद्मि राक्षसमेवैनं कामरूपिणमागतं वैदेह्यावचनं श्रुत्वा राक्षस्यो विधृता दिशः स्थिता काश्चिद्गताः काश्चिद् रावणाय निवेदितुं रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भीमाम् आख्यातुमुपचक्रमुः अशोकवनिका मध्ये राजन् भीमवपुः कपिः सीतया कृतसंवादस्तिष्ठत्यमितविक्रमः न च तं जानकी सीता हरिं हरिणलोचना अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति वासवस्या भवेद्धूतो दूतो वैश्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया तेन त्वद्भुतरूपेण यत्तत्तव मनोहरं नानामृगगणाकीर्णं प्रमष्टं प्रमदावनं न तत्र कश्चिदुद्देशो यस्तेन न विनाशितः यत्र सा जानकी सीता सतेन न विनाशितः जानकी रक्षणार्थं वा श्रमाद्वा नोपलक्ष्यते अथवा कः श्रमस्तस्या नैव सैव तेनाभिरक्षिता चारुपल्लवपुष्पाढ्यं यं सीता स्वयमास्थिता प्रवृद्धं शिंशुपावृक्षः स च तेनाभिरक्षितः तस्योग्ररूपस्योग्रं त्वं दण्डमाज्ञातुमर्हसि सीता सम्भाषिता येन तद्वनं च विनाशितं मनः परिगृहीतानां तां तव रक्षो गणेश्वर कः सीतामभिभाषेत यो नास्यात्यक्तजीवितः राक्षसीनां वचः श्रुत्वा रावणो राक्षसेश्वरः हुताग्निरिव जज्ज्वाला कोपसंवर्तिते क्षणः तस्य क्रुद्धस्य नेत्राभ्यां प्रापतन्नस्रविन्दवः दीप्ताभ्यामिव दीपाभ्यां सार्चिषः स्नेहबिन्दवः आत्मनः सदृशान् शूरान् किङ्करान्नाम राक्षसान् व्याधिदेशा महातेजा निग्रहार्थं हनूमतः
तेषामशीतिसहस्रं किङ्कराणां त्वरास्विनां निर्ययर्भवनात् तस्मात् कूटमुद्गरपाणयः महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनुमद्ग्रहणोन्मुखाः ते कपिं तं समासाद्य तोरणस्थमवस्थितम् अभिपेतुर्महावेगाः पतङ्गा इव पावकं ते गदाभिर्विचित्राभिः परिगैः काञ्चनाङ्गदैः आजघ्नुर्वानरश्रेष्ठं शरैश्चादित्यसन्निभैः मुद्गरैः पट्टसैः शूलैः प्रासतोमरशक्तिभिः परिवार्या हनुमन्तं सहसा तत्स्तुरग्रतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः क्षिता वा विद्यलाङ्गूलं ननादा च महास्वनं स भूत्वा सुमहाकायो हनुमन्मारुतात्मजः दृष्टमास्फोटयामासा लङ्कां शब्देन पूरयन् तस्या स्फोटितशब्देन महता जानुनादिना पेतुर्विहङ्गा गगनादुच्छैश्चेदमघोषयत् जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कामभिवाद्याच्च मैथिलीं समृद्ध्यार्थो गमिष्यामि मिषतां सर्वराक्षसां तस्य सन्नादशब्देन ते भवन् भयशङ्किताः ददृशुश्च हनुमन्तं सन्ध्यामेघमिवोन्नतं स्वामि सन्देशनिःशङ्कास्ततस्ते राक्षसा कपिं चित्रैः प्रहरणैर्भीमैरभिपेतुः सहस्रशः सतः परिवृतः शूरैः सर्वतः स महाबलः आससादाय सम्भीमं परिघं तोरणाश्रितं सतं परिघमादाय जघाना च निशाचरान् सपन्नगमिवादाय स्फुरन्तं विनतासुतः विचचाराम्बरे वीरः परिगृह्य च मारुतिः सहत्वा राक्षसान् वीरान् किङ्करान् मारुतात्मजः युद्धकाङ्क्षी पुनर्वीरस्तोरणं समुपाश्रितः ततस्तस्माद्भयान्मुक्ताः कतिचित्तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणाय निवेदयन् स राक्षसानां निहतं महद्बलं निशम्य राजा परिवृत्तलोचनः समादिदेशाप्रतिमं पराक्रमे प्रहस्तपुत्रं समरे सुदुर्जयम्। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे किङ्करनिषूदनं नाम 24 सर्गः।